श्री बिल्वाष्टकम् तिदलम् त्रिगुणाकारम् त्रिनेत्रम् च त्रयाऊदम् त्रिसंख्य पाप संहारम् एक बिल्वम् शिवअर्पणम् त्रिसंख्य बिल्वम् पत्रे सहृदक्षी कोमलम् शुभम् कोमलम् शुभम् शिव पूजा करिष्मि एक बिल्वम् शिवअर्पणम् एक बिल्वम् शिवअर्पणम् अखंड बिल्वम् पत्रे पूजिते नंदिकेसरे शुद्ध्यान्ते सर्पापेभ्यम् एक बिल्वम् शिवअर्पणम् शालिग्राम शिलामेकाम् विप्राण जातो चर्पते सोमयज्ञ महापुण्यम् एक बिल्वम् शिवअर्पणम् दन्तिकोटिसहस्राणि वाजपेयी च कोटिकन्या महादानम् एक बिल्वम् शिवअर्पणम् लक्ष्मणास्त्रम् उत्पन्नम् महादेव च प्रियम् बिल्वक्ष पश्यामि एक बिल्वम् शिवअर्पणम् दर्शनम् बिल्वक्ष स्पर्शनम् पापनाशनम् अघोर पाप संहारम् एक बिल्वम् शिवअर्पणम् मूलते ब्रह्म रूपाय मध्यते विष्णु रूपाय आग्रते शिव रूपाय एक बिल्वम् शिवअर्पणम् एक बिल्वम् शिवअर्पणम् बिलस्कम् इदं पुण्यं स पठे शिवसिन्धो शिवलोकवान् पुंसि शिव समोदिते भोलेनाथ कैलासी की जय।